एते सहस्रमयुधं पाशा मृत्योमत्यायन्तवे तान् यज्ञस्य मायया सर्वान् विजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थरसरुद्रमा विशान्तकः तेनानेनाभ्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ शान्ति शान्ति शान्तिः। ॐ एका च मे दृश्वश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतश्च मे त्रयोविंशतश्च मे पञ्चविंशतश्च मे सप्तविंशतश्च मे नवविंशतश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतश्च मे चतुर्विंशतश्च मे अष्टाविंशतश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च घृतश्च सुभश्च भुवश्च मूर्धा दिव्यस्नियश्चान्द्यायनश्चान्द्यश्च भौमनश्च भुवनश्चाधिपतिश्च इडादे बहुर्मणूर्यज्ञनि बृहस्पतिरुक्तामतानि सपुंशिषत् विश्वे देवासु उक्तवाच पृथिवीर्मा धर्मामाहि पुंशे मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुमदिष्यामि मधुमतिं देवेभ्यो वाचमुद्याचकं श्रूषेण्या मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै श्री साम्ब सदाशिवायेति समर्पयामि। सद्गुरुनाथायेति समर्पयामि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं तु मया देव परिपूर्णं तथस्तु मे। अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासोऽहमिति मां मत्वा क्षम्यतां गुरुदेव क्षम्यतां गुरुदेव क्षम्यतां गुरुदेव। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष गुरुनाथ रक्ष रक्ष गुरुनाथ रक्ष रक्ष गुरुनाथ।